सर्वेभ्यो नमस्काराः। अयमस्माकम् अष्टमः पाठः अस्ति। प्रार्थनाश्लोकैः पाठस्य आरम्भम् अधुना कुर्मः। ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। मन्नाथ श्रीजगन्नाथो मद्गुरु श्रीजगद्गुरुः ममात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। ओम शांति शांति शान्तिः। सर्वेभ्यो पुनरेकवारं प्रणामान् समर्पयामि। एषः अस्माकम् अष्टमः पाठः। अस्माभिः परिचयग्रन्थे प्रथमे पाठे तत्र विषयाः पठ्यन्ते। अधुना अहं टिप्पणीं दर्शयामि, तदनन्तरं पाठस्य आरम्भं करोमि च। अस्तु, इदानीं तत्र सप्तमस्य पाठस्य अभ्यासकार्यम् अहं किं वदामि स्म इत्युक्ते गृहकार्यम् इति पदस्य प्रयोगं कृतवान्, किन्तु इतः परम् अहं गृहकार्यम् इति पदस्य प्रयोगं न करोमि, अभ्यासकार्यम् इति पदस्य प्रयोगं कर्तुम् इच्छामि, यतोहि अयम् अभ्यासः एव। अस्तु, इदानीम् अभ्यासार्थं इतोपि किं लिखितम् अत्र, अभ्यासार्थं वाक्यानि दास्यन्ते इति। इत्युक्ते भवन्तः सर्वे अपि कर्तरि कर्मणि प्रयोगे अभ्यासं कुर्वन्ति, किन्तु इतोपि अभ्यासः आवश्यकः। अयं कश्चन कठिनः विषयः। अभ्यासार्थम् अहं वाक्यानि दास्यामि। येषां बहूनि वाक्यानि दुष्टानि अभवन् तत्र चिन्तां मा कुर्वन्तु, निराशा मास्तु। अभ्यासेन कालक्रमेण तथैव स्पष्टता आगमिष्यति। अतः तत्र चिन्तायाः प्रसक्तिः मास्तु एव। आदौ सर्वमपि कष्टम् इत्येव अनुभूयते। इदानीं यदा वयम् आदौ प्रप्रथमवारं रामशब्दस्य पठनं कृतवन्तः तदा अहो कति रूपाणि, प्रथमा विभक्तिः सप्तमी विभक्तिपर्यन्तमस्ति, किमर्थमत्र द्विवचनमपि अस्ति इति प्रायः अस्माभिः सर्वैः अनुभूतं, बहु कष्टमिति। अधुना रामशब्दं पृच्छामि चेत् भवन्तः किं झटिति क्षणेन एव वक्तुम् अर्हन्ति। अतः अधुना रामशब्दः क्लिष्टः इति न भासते। तथैव कर्मणि प्रयोगः, कर्तरि प्रयोगः इत्यादि विषयाः अपि क्रमेण सरलाः भविष्यन्ति। अतः तत्र चिन्तायाः आवश्यकता नास्ति, निराशायाः अपि आवश्यकता नास्ति। निराशां मा कुर्वन्तु इत्येव अहं वदामि। अधुना कृपया परिचयग्रन्थं स्वीकुर्वन्तु हस्ते। तत्र काव्यकथा इति भागः अस्ति। पुटसङ्ख्या अस्ति 15, पेज् नम्बर् 15 इति पुटसङ्ख्या। अस्मिन् परिचयग्रन्थे रघुवंशमाश्रित्य कथाभागाः स्थापिताः सन्ति। किमिदं रघुवंशम् इति अस्माकं कुतूहलं भवति। अतः अहं किञ्चित् वदामि। संस्कृतवाङ्मये, संस्कृतसाहित्ये पञ्चमहाकाव्यानि सन्ति इति ज्ञातव्यं। कानि एतानि पञ्चमहाकाव्यानि इत्युक्ते कुमारसम्भवम्। कः एषः कुमारः इत्युक्ते कार्तिकेयः। कुमारस्य जन्म, कुमारस्य सम्भवं, तत्र तारकासुरस्य वधः कर्तव्यः इति स्थितिः आसीत्। तदर्थं सर्वे देवाः तत्र शिवलोकं गत्वा प्रार्थयन्ति। पुनश्च कार्तिकेयस्य जन्म
भवति। तदनन्तरं तत्र तरकासुरस्य हननम् अपि साधितं भवति। तत् सर्वमपि अत्र कुमारसम्भवे वर्णितम्। अस्य कुमारसम्भवस्य रचयिता अस्ति महाकविः कविकुलगुरुः कालिदासः। एवमेव रघुवंशम् इति अस्ति। रघुवंशे श्रीरामस्य कथा अन्तर्भवति। तत्र सर्गद्वयं वा सर्गत्रयं तत्र रघुवंशे श्रीरामस्य कथा। तर्हि भगवतः श्रीरामचन्द्रस्य पूर्वजानामपि कथा अस्ति। तदनन्तरं भगवतः श्रीरामचन्द्रस्य अन्वयस्य अपि कथा अस्ति। इत्युक्ते लवकुशयोः अपि कथा अस्ति। तत्सर्वं रघुवंशे वर्णितं वर्तते। एवमेव किरातार्जुनीयं भारविः इति महाकविः, नैषधीयचरितम् अत्र श्रीहर्षः इति महाकविः, शिशुपालवधम् इति अत्र माघः इति महाकविः। अस्माकं लक्ष्यं भवतु यत् संस्कृतभाषाज्ञानं सम्पाद्य कदाचित् एतानि पञ्चमहाकाव्यानि पठनीयानि। एतानि पञ्चमहाकाव्यानि मम जीवनकाले एतानि पञ्चापि महाकाव्यानि पठनीयानि इति तत्र कश्चन सत्सङ्कल्पः भवतां सर्वेषां भवतु। रघुवंशः इति महाकाव्यम् अस्ति। अस्मिन् रघुवंशे 19 इत्युक्ते 19 सर्गाः सन्ति। सर्गः इत्युक्ते तत्तु विभजनस्य नाम सर्गाः इति। यथा रामायणे अपि तत्र बालकाण्डम्, अयोध्याकाण्डम् इति अस्ति। पुनः बालकाण्डे अपि बहवः सर्गाः सन्ति। तद्वदेव अत्र अस्मिन् महाकाव्ये अपि सर्गाः इति 19 सर्गाः सन्ति। तत्र 19 अपि सर्गेषु आहत्य प्रायः कति श्लोकाः सन्ति इत्युक्ते अत्र 500 उत्तर 1000 श्लोकाः सन्ति अस्मिन् रघुवंशाख्ये महाकाव्ये। तर्हि इदानीम् अस्माकं ग्रन्थे अत्र रघुवंशस्य कश्चन भागः सरलसंस्कृतेन अत्र लिखितम् अस्ति। तर्हि अस्माभिः दिलीपस्य शापवृत्तान्तः इति अस्याः कथायाः शीर्षकम् अस्ति। तर्हि अयं कथाभागः अस्माभिः केनापि पठनीयः। तर्हि कः पठति? किमर्थं पूर्णतया न दृश्यते? अस्तु, एक्सिट पिक्चर इन पिक्चर। अस्माभिः के सन्ति? बहवः सन्ति अद्य। साधु। तर्हि मण्ड्यातः या राधिका भगिनी अस्ति, जेपी राधिका भगिनी किल? श्रूयते वा भगिनी? राधिका भगिनी? नमस्ते महोदय। अस्तु, तर्हि भवती दिलीपस्य शापवृत्तान्तः इति कथाभागं पठतु। तत्र परिचयग्रन्थे पेज नंबर 15 मध्ये पुटसङ्ख्या अस्ति 15। आम्। दिलीपस्य शापवृत्तान्तः। दिलीपः सूर्यवंशस्य नृपः। तस्य सुतः रघुः, रघुराजः प्रसिद्धः। अतः अयं वंशः रघुवंशः इति ख्यातः। रघुवंशे वैवस्वतमनुः प्रथमः पुरुषः। दिलीपः प्रजावत्सलः आसीत्। सुदक्षिणा तस्य पत्नी। दिलीपः बहुकालं पुत्ररहितः आसीत्। अतः सः चिन्ताक्रान्तः अभवत्। वसिष्ठः दिलीपस्य आचार्यः। दिलीपः वसिष्ठं द्रष्टुं संकल्पितवान्। अतः सः सचिवेषु राज्यभारं निक्षिप्तवान्। सुदक्षिणा सहितः वसिष्ठाश्रमं गतवान्। तत्र नृपः वसिष्ठाय स्वचिन्तां निवेदितवान्।
कुतः मम सन्ततिः नास्ति इति प्रश्नं कृतवान्। वसिष्ठः कारणम् अचिन्तयत्। आचार्यः अकथयत्, नृप, त्वं कदाचित् स्वर्गं गतवान्, तत्र त्वं देवेन्द्रं सेवितवान्, ततः त्वं प्रत्यागतवान्। तदा मार्गमध्ये कामधेनुः आसीत्। सा कल्पवृक्षस्य छायायाम् आसीत्। त्वं कामधेनुं न दृष्टवान्, न च नमस्कृतवान्। कामधेनुः कुपिता अभवत्, शापं दत्तवती। अतः तव सन्ततिः नास्ति, तस्याः सन्ततिं पूजय, तदा तव सन्तानः भविष्यति इति। दिलीपः पृष्टवान्, शापवाक्यं मया न श्रुतं, कुतः इति। आचार्यः अकथयत्, गङ्गा प्रवाहः आसीत्, अतः तत् न श्रुतं। नृपः अपृच्छत्, इदानीं किं करोमि इति। वसिष्ठः अवदत्, आश्रमे नन्दिनी अस्ति, सा कामधेनोः पुत्री, तां पूजय, वन्यजीवनम् आचर, अनुग्रहः भविष्यति इति। नृपः अङ्गीकृतवान्। सः पर्णशालायां वासम् अकरोत्। सुदक्षिणा अपि तत्रैव स्थिता। नृपः राजवैभवम् अत्यजत्। कुशानां शयने सुतः कुशानां शयने सुप्तः। प्रातःकाले धेनुं सुदक्षिणा सहितः पूजितवान्। नन्दिनी वनम् अगच्छत्। नृपः ताम् अनुगतवान्। जागरूकः धेनुम् 21 दिनानि सेवितवान्। साधु साधु। इदानीं योगानन्दवर्यः, योगानन्द महोदय, भवान् पुनः पठतु। किन्तु कथं कुर्मः इत्युक्ते तत्र सम्पूर्णस्य पठनं मास्तु, अंशशः पठामः। यावत्पर्यन्तम् अहं पर्याप्तम् इति वदामि तावत्पर्यन्तं पठनीयं। पुनः दिलीपः सूर्यवंशस्य नृपः इति आरम्भ। अस्तु महोदय। दिलीपस्य शापवृत्तान्तः। दिलीपः सूर्यवंशस्य नृपः। तस्य सुतः रघुः, रघुराजः प्रसिद्धः। अतः अयं वंशः रघुवंशः इति ख्यातः। रघुवंशे वैवस्वतमनुः प्रथमः पुरुषः। दिलीपः पर्याप्तं। प्रजावत्सलः। एतावत् पर्यन्तं यदि कश्चन प्रश्नः अस्ति चेत् भवन्तः पृच्छन्तु। अस्माभिः अत्र किं ज्ञातव्यं, कथं कथायाः पठनं कर्तव्यम्। अत्र एकः अंशः अस्ति यत् कथायाः विषयः ग्राह्यः इत्युक्ते का कथा, तत्र किं प्रचलति, पुनश्च यदि कथासम्बद्धाः प्रश्नाः क्रियन्ते चेत् तेषां प्रश्नानाम् उत्तराणि वक्तुम् अस्माकं ज्ञानं भवेत् इति कश्चन कथायाः स्थूलपरिचयः। किन्तु प्रतिपदमपि अस्माकं ज्ञानं भवतु। प्रतिपदम् इत्युक्ते इदानीं दिलीपः, अत्र का विभक्तिः किं वचनं, सूर्यवंशस्य, तत्र कः शब्दः वर्तते, का विभक्तिः किं वचनं, नृपः। अस्तु, नृपः इति पदस्य पर्यायपदानि सन्ति वा इत्येवम् अस्माकं मनसि विचारः भवतु। अस्तु, एतेषु 5 वाक्येषु प्रश्नः अस्ति वा? नास्ति महोदय। किञ्चित् अवसरं कल्पयामः, नास्ति चेत् अग्रे गच्छामः। किञ्चित् प्रतीक्षां करोमि, अन्ये पृच्छेयुः। अस्ति महोदय। कः प्रश्नः? प्रथमवाक्ये दिलीपः सूर्यवंशस्य नृपः आसीत् किल? अत्र क्रियापदमेव न दृश्यते। प्रथमे वाक्ये दिलीपः सूर्यवंशस्य नृपः, क्रियापदं नास्ति अस्मिन् वाक्ये। तादृशसन्दर्भे अस्माभिः किं कर्तव्यं?
तत्र अध्याहारः इति एकं पदमस्ति। अध्याहारः अध्याहारः इति पदस्य कः अर्थः? इदानीम् अस्मिन् वाक्ये क्रियापदस्य अभावात्, अभावः नाम एब्सेन्स्, क्रियापदस्य अभावात् स्पष्टं नास्ति वाक्यं, तदा अस्माभिः किमपि पदं चिन्तनीयं। तत् पदं चिन्तयित्वा तत्र वाक्ये योजनीयम्। इदानीम् अहम् एकं पदं चिन्तयामि, आसीत् इति। दिलीपः सूर्यवंशस्य नृपः आसीत्। वाक्ये तत् पदं न लिखितं, किन्तु अत्र अध्याहारः कृतः। मीनिङ्ग्फुल् गेस्। अध्याहारः नाम तत्र अमरकोशे तर्कः, अध्याहारः, अध्याहारः नाम तर्कः, तर्कः नाम अध्याहारः, अध्याहारः नाम मीनिङ्ग्फुल् गेस्। यदि किमपि पदं श्लोके वा वाक्ये वा साक्षात् न दृश्यते चेत् किमपि पदम् अस्माभिः चिन्तनीयं। तत् पदं विचिन्त्य तस्य पदस्य योजनेन तत् वाक्यं पूरणीयं। तर्हि अत्र दिलीपः सूर्यवंशस्य नृपः आसीत्। आसीत् इति अध्याहारः। उत्तमः प्रश्नः। अन्यः अपि संशयः अस्ति। अस्तु, पृच्छतु पृच्छतु। प्रश्नकरणेन एव अन्येषामपि ज्ञानवर्धनम्। अस्तु, अत्र अयमेव वाक्यः। इदमेव वाक्यं। वाक्यमिति नपुंसकलिङ्गम्। इदमेव वाक्यम्। अयम् इति पुल्लिङ्गे, इदम् इति नपुंसकलिङ्गे। इदमेव वाक्यम्। इदमेव वाक्यं। दिलीपः सूर्यवंशस्य नृपः आसीत्। अत्र किमर्थं नृपः द्वितीयविभक्ति नास्ति? भगिनी पृच्छति, दिलीपः सूर्यवंशस्य नृपः आसीत् इति वाक्ये किमर्थं दिलीपः सूर्यवंशस्य नृपम् आसीत् इति किमर्थं वाक्यं नास्ति इति भगिनी पृच्छति। इदानीम् अस्मिन् वाक्ये कस्य विषये विवरणं क्रियते? दिलीपस्य विषये। दिलीपः कीदृशः मानवः? सः सामान्यः मानवः न, सः कश्चन विशेषः, मानवविशेषः। इत्युक्ते तस्य समाजे अथवा लोके तस्य किमपि विशिष्टं स्थानम् अस्ति। तस्य स्थानस्य नाम नृपत्वम् इत्येव, नृपः इति। दिलीपः नृपः। अत्र कर्मपदं न अपेक्षितम्। अतः दिलीपः कर्तृपदं, कर्तृपदस्य एव कीदृशं तत् पदम् इत्युक्ते तत्र पदार्थः दिलीपः इति पदं, सः दिलीपः कीदृशः आसीत्? सः नृपः आसीत् इति। अतः विशेष्यविशेषणभाववत् अत्र विशेष्यविशेषणभावः अस्ति इति न वदामि, किन्तु तद्वत् तत्र व्यवहारः। इदानीं नृपम् इत्युक्ते तर्हि तत्र कर्मसंज्ञा भवति। दिलीपः नृपं जानाति, दिलीपः नृपं वदति, तर्हि सः अन्यः जनः भवति। अत्र दिलीपः एव नृपः, अपरः कश्चन अन्यः नृपः न। दिलीपः नृपः, दिलीपः एव नृपः अत्र। अतः दिलीपः इति पदं प्रथमा विभक्त्याम् अस्ति, अतः नृपः इति पदमपि प्रथमा विभक्त्यामेव भवतु। समाधानं प्राप्तं वा? किञ्चित् समाधानं प्राप्तम्। अस्तु। दिलीपस्य पुत्रः, सुतः नाम पुत्रः रघुः। रघुः अधिकां प्रसिद्धिं प्राप्तवान्। अतः ततः परं रघुवंशः इति ख्यातिः प्राप्ता। किन्तु रघोः जन्मनः पूर्वं तत्र सूर्यवंशः इत्येव प्रसिद्धिः आसीत्। किन्तु यदा रघुः
जन्म प्राप्य जीवन निर्वहणं कृत्वा जीवने सर्वमपि साधितवान् तदा एषः वंशः रघुवंशः इति प्रसिद्धिः आगता। रघुजन्मपर्यन्तं सूर्यवंशः इति प्रसिद्धिः, ततः परं रघुवंशः इति प्रसिद्धिः। प्रसिद्धिः नाम फेम्, कीर्तिः। नृपः इति पदस्य पर्यायपदानि राजा राजा। इदानीम् अत्र मम प्रश्नः अस्ति, किं साधु, राजः अथवा राजा? राजा राजा तर्हि प्रथमविभक्ति महाराजा वा महाराजः वा? महाराजः। इदानीम् असमस्तपदे राजः राजा इत्येव, राजन् शब्दः राजा राजानौ राजानः, किन्तु समस्तपदे यथा महा इति तत्र पूर्वभागः अस्ति तदा राजः रामशब्दवत् भवति। महाराजः महाराजौ महाराजाः। यदि असमस्तं पदमस्ति इत्युक्ते तत्र पदद्वयस्य संयोगः नास्ति, केवलं राजा इत्येव, तदा राजन् शब्दः नकारान्तः, राजा राजानौ राजानः। अतः अत्र रघुराजः इति उक्तम्। किम् एतद् वाक्यं? रघुवंशे वैवस्वतमनुः प्रथमः पुरुषः। कः अर्थः अस्य वाक्यस्य? प्रथमः पुरुषः इत्युक्ते अन्ये सर्वे अपि स्त्रीजनाः आसन् इति वा? पूर्वजः अस्ति। पूर्वजः, पूर्वजेषु अपि प्रप्रथमः मानवः तत्र ब्रह्मपुत्राः सन्ति। तेषु ब्रह्मपुत्रेषु यः प्रप्रथमतः नृपपदवीम्, अधिपतिपदवीं, प्रजापतिपदवीं स्वीकृतवान्। किमर्थं? प्रजापालनाय। तस्य नाम अस्ति वैवस्वतः इति। वैवस्वतमनुः। तत्र मनवः सन्ति किल, बहवः मनवः सन्ति, तेषु एषः कश्चन मनुः, तस्य नाम वैवस्वतमनुः इति। विवस्वान् वैवस्वतमनुः इति। अस्तु, अग्रे योगानन्द महोदय अग्रे अनुवर्तनं करोतु पठनस्य। दिलीपः प्रजावत्सलः आसीत्। दिलीपः महोदय अग्रे इत्युक्ते परिच्छेदम्, एक पैराग्राफ परिच्छेदं पठतु। पैराग्राफ, वन पैराग्राफ यू कंप्लीट। दिलीपः प्रजावत्सलः आसीत्। सुदक्षिणा तस्य पत्नी। दिलीपः बहुकालं पुत्ररहितः आसीत्, अतः सः चिन्ताक्रान्तः अभवत्। वसिष्ठः दिलीपस्य आचार्यः। दिलीपः वसिष्ठं द्रष्टुं संकल्पितवान्, अतः सः सचिवेषु राज्यभारं निक्षिप्तवान्। सुदक्षिणासहितः वसिष्ठाश्रमं गतवान्। तत्र नृपः वसिष्ठाय स्वचिन्तां निवेदितवान्। कुतः मम सन्ततिः नास्ति इति प्रश्नं कृतवान्। धन्यवादः महोदय। गभीरतया पश्यन्तु एतं भागं। प्रश्नाः सन्ति चेत् पृच्छन्तु। Excuse me, sir. If I want to change Dilipah Bahukalam Putra Rahitah Asit in a negative sentence, then how does it happen?
नेगेटिव् इत्युक्ते एकम् उदाहरणं Like Dilipah Bahukalam did not have kids. तदेव पुत्ररहितः इत्यस्य सः एव अर्थः डिड् नाट् हेव् किड्स् इत्येव अर्थः हाँ, so पुत्र नहीं थे, उसके पुत्र नहीं थे. We can't say like that. Nasit. We don't say nasti. तथा वा दिलीपस्य बहुकालं पुत्राः न आसन् हाँ, okay. Got it. दिलीपस्य बहुकालं दीर्घकालं पुत्राः न आसन् इति वाक्यं भवति न आसन् आम् आसीत् इत्यपि भूतकालः एव किन्तु एकवचनम् आसन् इति बहुवचनम् आसीत् आस्ताम् आसन् Yeah, got it, sir. Got it. Thank you. सन्ततिः इति किं रूपम्? सन्ततिः इति तत्र स्त्रीलिङ्गं पदम् अर्थः अस्ति अपत्यानि इति अपत्यम् इति एकं पदम् अस्ति चैल्ड् इति अर्थः अपत्यं नपुंसकलिङ्गम् अपत्यानि इत्युक्ते चिल्ड्रन् तस्य सन्ततिः इत्युक्ते अपत्यानि सन्ततिः इति तत्र एकवचनं किन्तु अर्थः सः एव बहुवचने मतिशब्दवत् जनः शब्द इव सन्ततयः मतिशब्द मतिः मति मतयः मम प्रश्नः अस्ति सन्ततिः बहुवचनं वा नास्ति सर्वशब्दवत् यथा सर्वः सर्वौ सर्वे इति अस्ति किल सर्वः इति पदेन एव तत्र बहुत्वं लक्ष्यते तद्वदेव सन्ततिः इति एकवचनं रूपम् एकवचनं किन्तु अर्थः किं तत्र समूहस्य एव अर्थः बहुत्वस्य एव अर्थः You are asking whether it is a word that indicates one child or a children as a group. सन्ततिः यथा सर्वशब्दः अस्ति सर्वः एकवचनं किन्तु अर्थः कः तत्र बहुत्वस्यापि विवक्षा अस्ति तद्वदेव सन्तति शब्दस्यापि अस्तु एकं वाक्यम् अहं वदामि अत्र दिलीपः कथायां किं लिखितम् अतः सः सचिवेषु सचिवाः नाम के कः सचिवः भवति मन्त्री वा मन्त्री मन्त्री इति गुणिन् शब्दवत् मन्त्री मन्त्रिणौ मन्त्रिणः किन्तु सचिवः इति रामशब्दवत् सचिवः सचिवौ सचिवाः सचिवेषु मन्त्रिजनेषु राज्यभारं निक्षिप्तवान् नाम स्थापितवान् इति अर्थः रेस्पान्सिबिलिटी ट्रान्स्फर् अहं बहिः गच्छामि इदानीं चिन्तयन्तु भवन्तः कदाचित् अहं पाठं कर्तुं न शक्नोमि तर्हि तदा अहं पाठभारं कस्मिंश्चित् छात्रे निक्षिपामि पाठस्य भारं नाम पाठस्य उत्तरदायित्वं तद् अहं कस्मिंश्चित् छात्रे निक्षिपामि इत्युक्ते स्थापयामि रेस्पान्सिबिलिटी ट्रान्स्फर् करोमि इति अर्थः अलोकेट् महोदय अलोकेटिंग किं योगानन्द वर्य कः प्रश्नः अलोकेटिंग अत्र तु आम् तथैव आम् अस्तु अग्रे पठतु योगानन्द महोदय वसिष्ठः कारणम् अचिन्तयत् आचार्यः अकथयत् नृप त्वं कदाचित् स्वर्गं गतवान् तत्र
त्वं देवेन्द्रं सेवितवान् ततः त्वं प्रत्यागतवान् तदा मार्गमध्ये कामधेनुः आसीत् सा कल्पवृक्षस्य छायायाम् आसीत् त्वं कामधेनुं न दृष्टवान् न च नमस्कृतवान् कामधेनुः कुपिता अभवत् शापं दत्तवती अतः तव सन्ततिः नास्ति तस्याः सन्ततिं पूजय तदा तव सन्तानः भविष्यति पर्याप्तम् अत्र कर्मणि किमपि वाक्यम् अस्ति वा अस्मिन् परिच्छेदे इन् दिस् पैराग्राफ् कर्मणि किमपि वाक्यं दृश्यते वा कर्मणि प्रयोगे नास्ति अस्मिन् परिच्छेदे सर्वाणि वाक्यानि कर्तरिप्रयोगे सन्ति वसिष्ठः कारणम् अचिन्तयत् यदि एतद् वाक्यं कर्मणि वक्तव्यं चेत् वसिष्ठः कारणम् अचिन्तयत् एतद् वाक्यं कर्मणि वक्तव्यं वसिष्ठः कारणम् अचिन्तयत् कोऽपि प्रयत्नं करोति वा वसिष्ठेन कारणः चिन्त चिन् वसिष्ठः कारणः वसिष्ठेन इति समीचीनमस्ति वसिष्ठेन तत् समीचीनमस्ति वसिष्ठेन कारणः अचिन्त्यत वसिष्ठेन कारणम् अचिन्त्यत इति वा अचिन्त्यत अधुना मम किं वैट् बोर्ड् दृश्यते वा आं महोदय तर्हि वसिष्ठेन इति तृतीया विभक्तिः कारणम् इति नपुंसकलिङ्गं पदमेव अतः प्रथमा विभक्तौ अपि कारणम् इत्येव भवति वसिष्ठेन कारणं तत्र पूर्वं किम् आसीत् अचिन्तयत् अत्र कः लकारः लङ् लकारः भूतकालः तर्हि अत्र किं भवति अचिन्त्यत अचिन्त्यत यथा अवन्दत अवन्दत इति भवति किल वन्द् धातोः वन्द् धातोः आत्मनेपदीरूपं लङ् लकारं स्वीकरोति अवन्दत अचिन्त्यत कारणम् अचिन्त्यत केन वसिष्ठेन वसिष्ठेन कारणम् अचिन्त्यत अत्र क्रियापदं कर्मपदम् अनुसरति कर्तरी क्रियापदं कर्तृपदम् अनुसरति वसिष्ठः अचिन्तयत् किम् अचिन्तयत् कारणम् अचिन्तयत् अत्र अचिन्त्यत किम् अचिन्त्यत कारणम् अचिन्त्यत केन वसिष्ठेन इति प्रक्रिया अचिन्त्यत अवन्दत इति अस्तु अग्रे योगानंद वर्य दिलीपः पृष्टवान् शापवाक्यं मया न श्रुतं कुतः इति आचार्य अकथयत् गङ्गाप्रवाहः आसीत् अतः तत् न श्रुतम् इति नृपः अपृच्छत् इदानीं किं करोमि इति वसिष्ठः तत्र गङ्गाप्रवाहः आसीत् गङ्गाप्रवाह कारणात् अधिकः शब्दः अतः सः न श्रुतवान् शापवाक्यं न श्रुतवान्
इत्युक्ते केवलं तत्र जलप्रवाहस्य एव शब्दः अधिकः आसीत्, अतः सः उक्तं शापवाक्यं तेन न श्रुतम्। अत्र शापवाक्यं मया न श्रुतम्, एतत् कीदृशं वाक्यं? कर्मणि अस्ति वा कर्तरि अस्ति वा? कर्मणि प्रयोगः कर्मणि प्रयोगः कर्मणि प्रयोगः। यदि एतत् कर्तरि वक्तव्यं चेत् शापवाक्यं मया न श्रुतं, कर्तरि किं भवति? अहं शापवाक्यं न श्रुतवान्। साधु। एवं यदा भवन्तः कथां पठन्ति स्वतः एव प्रयत्नं कुर्वन्तु। एवम् अस्तु एतत् कर्तरि अस्ति, यदि कर्तरि वक्तव्यं चेत् कथम् इति स्वतः एव विचारं कृत्वा प्रयत्नं कुर्वन्तु। साधु। कोऽपि प्रश्नः अस्ति वा? अस्तु अग्रे योगानन्दवर्य। एतत् वाक्यं महोदय पृच्छतु भगिनि। शापवाक्यं मया कुतः न श्रुतम् इति अपि भवति किल? आमां तदेव। तत्र आदौ सः किं जातम् इति वदति, तदनन्तरं प्रश्नकरणं करोति। व्यवहारे तथा भवति किल? किन्तु तत्र एकवाक्यत्वम् अपि शक्यते। शापवाक्यं मया कुतः न श्रुतम् इत्यपि शक्यते। अस्तु। अनुवर्तनं भवतु योगानन्द महोदय। वसिष्ठः अवदत्, आश्रमे नन्दिनी अस्ति, सा कामधेनोः पुत्री, तां पूजय, वन्यजीवनम् आचर, अनुग्रहः भविष्यति इति। अन्तिमपर्यन्तं पठित्वा समापयतु महोदय। नृपः अङ्गीकृतवान्। सः पर्णशालायां वासम् अकरोत्। सुदक्षिणा अपि तत्रैव स्थिता। नृपः राजवैभवम् अत्यजत्। कुशानां शयने सुप्तः। प्रातःकाले धेनुं सुदीक्षिणासहितः पूजितवान्। नन्दिनी वनम् अगच्छत्। नृपः ताम् अनुगतवान्। जागरूकः धेनुम् 21 दिनानि सेवितवान्। साधु। अत्र कोऽपि प्रश्नः अस्ति वा मित्राणि? सुदक्षिणा अपि तत्रैव स्थिता। इदं वाक्यं कर्मणि अस्ति वा कर्तरि अस्ति? इदं वाक्यं कर्तरि अस्ति। स्थिता इति किं रूपम् अस्ति? कुत्रेण आगच्छति? स्थिता इति स्था धातुः। तिष्ठति, तिष्ठतः, तिष्ठन्ति इति क्रियापदम् अस्ति किल? तत्र मूलधातुः अस्ति स्था। स्था धातुः। स्था धातुः क्तप् प्रत्ययः। तदा स्थितः इति पुल्लिङ्गे, स्थिता इति स्त्रीलिङ्गे, स्थितम् इति नपुंसकलिङ्गे। इदानीं भवत्याः प्रश्नः, तप् प्रत्ययः तु केवलं कर्मणि प्रयोगे भवति इति गतपाठे भवता उक्तम्। अत्र तु कर्तरि अस्य प्रत्ययस्य प्रयोगः वाक्ये दृश्यते, कथम् इति प्रश्नः भवतां मनसि अस्ति चेत् तस्य समाधानं मया तत्र टिप्पणी मध्ये अपि अहं स्टार् लिखित्वा उक्तवान्। तप्रत्ययः प्रायः नाम 90% 90% कर्मणि प्रयोगे एव भवति, किन्तु अपवादः अस्ति, एक्सेप्शन् अस्ति। केषाञ्चन धातूनां तप्रत्ययान्तानां धातूनां प्रयोगे कर्तरि अपि भवति। फॉर सम धातुस् ओन्ली
even when we add ktap pratyaya, it is eligible for them to be used in kartari. In one of those dhatus is tha dhatu. Now next question, which are those dhatus? This is the one that you spoke about, the exception in the last class? This is one such exception. Okay. I am apavadaha. Sudakshina sthitha. Sthitavati इत्यपि शक्यते. सुदक्षिणा अपि तत्रैव स्थितवती इति तत्र क्तवतु प्रत्ययः. किन्तु अत्र क्तप् प्रत्ययः अपि कर्तरि अस्ति. सुदक्षिणा अपि तत्रैव स्थिता इति. इदानीं भवतां पुनः अपरः प्रश्नः. तत्र केषां केषां धातूनाम् एवं रीत्या अपवादः अस्ति. Which are those exception dhatus for which even after we adding tap pratyaya we can use it in kartari iti. Tadartam kachit avalihi nasti. There is no such specified list. Punaha prashnaha, if there is no specified list, then how can we know? Tatra shishta vyavaharena eva jnayate. Loka vyavaharena eva jnayate. We have to see the Samskrita Vangmayam. We have to listen to those who are proficient in this language. And we have to see which are those dhatus which they are using. After adding tap pratyaya also in kartari, then we will know, okay, these are some of those common dhatus which you can use even in kartari also. Amongst those, sthitha is one. Like this, as we keep going ahead, we will recognize more such. In this paragraph only, there is one more such instance. Can anybody identify? Yatra kartari tap pratyayah asti. Suptaha va? Saha suptaha. Kushanam shayane suptaha. Kaha nrupaha. Suptaha ityapi asti. Tatra kartrupadam na likitam. Tatra nrupaha suptaha va nrupena suptaha va iti sakshat na likitam. Kintu atra suptaha nrupaha kushanam shayane suptaha ityeva purnam vakyam. Tarhi suptaha ityatrapi tatra ktap pratyayantah shabdah. Kta pratyaya antah shabdah. Yasya shabdasya ante antima bhage asti saha shabdah ktap pratyayantah shabdah. So atrapi ktap pratyayantah shabdah kartari drishyate. Astu kinchit tippanim aham darshayami aduna. अत्र केचन एव अंशाः मया लिखिताः. नृपः इत्यस्य पर्यायपदानि सन्ति. अधिपः, नरपति, राजा, नृपतिः इति. सुतः, दिलीपस्य सुतः रघुः. सुतः नाम तनयः, पुत्रः. तत्र रघुवंशः इति रघुराजः प्रसिद्धः इति तत्र तृतीयं वाक्यं. प्रसिद्धः नाम प्रख्यातः, कीर्तियुक्तः इति. पुनः अयं वंशः रघुवंशः इति ख्यातः. ख्यातः इत्यस्यापि समानः अर्थः. विश्रुतः इत्युक्ते फेमस् इत्येव अर्थः. प्रसिद्धः, प्रख्यातः, ख्यातः, विश्रुतः इति अनेकानि पदानि सन्ति एकस्मिन्नेव अर्थे. प्रजावत्सलः. प्रजावत्सलः इत्युक्ते प्रजासु वत्सलः. वत्सलः नाम स्नेहयुक्तः. Extremely compassionate and loving towards the citizens. Prajasu iti saptami vibhaktihi bahuvachanam. Vatsalah स्नेहयुक्तः इति अर्थः. पुनः तत्र दिलीपः वसिष्ठं द्रष्टुं संकल्पितवान्. संकल्पितवान् तत्र क्तवतु प्रत्ययः अस्ति. तर्हि तत्र सम् इति उपसर्गः. कृप् इति कश्चन धातुः वादिगणे अस्ति. क्तवतु प्रत्ययः. संकल्पं कृतवान् इति अर्थः. तर्हि संकल्पः इति पदस्य कः अर्थः? संकल्पः कश्चन मानसिकः व्यापारः. मनसा यः व्यापारः क्रियते कश्चन व्यापार विशेषः अस्ति संकल्पः. अहम् इदं करोमि, अहं तत् करोमि इति व्यापारः एव संकल्पः.
इदानीम् एतत् सर्वं भवद्भिः ज्ञातव्यम् इति नास्ति। अस्मिन्नेव परिचयस्तरे अपि किं तत्र मूलधातुः कः, कः प्रत्ययः, कः अर्थः, सर्वमपि ज्ञातव्यं वा इति नास्ति। तत्र केवलं भवतां जिज्ञासा शमनार्थम् अथवा जिज्ञासायाः तृप्त्यर्थम् अहं किञ्चित् वदामि। यावत् शक्यते भवन्तः एतेषां विषयाणां ग्रहणं कुर्वन्तु। परीक्षादृष्ट्या एतावत् ज्ञानं न अपेक्षितमेव, किन्तु एतादृशचर्चायाः संस्कारः भवतु इत्युक्ते we should get used to as we go along it. तद् मनसि कृत्वा एव अहं किञ्चित् अत्र टिप्पणीं लिखितवान्। निक्षिप्तवान् तत्र नी इति उपसर्गः, क्षिप् धातुः, क्षिपति, त्रो, वयं प्रवेशस्तरे पठितवन्तः। त्रो, सः व्यर्थं सर्वं क्षिपति इति धातुः, तत्र क्तवतु प्रत्ययः। निक्षेपं कृतवान्, न्यासं कृतवान्। अत्र नी उपसर्गः योज्यते चेत् अर्थस्य किञ्चित् परिवर्तनं भवति। डजंट कम इन द मीनिंग ऑफ थ्रो, इट कम्स इन हैंडिंग ओवर असाइनमेंट ऑफ रेस्पॉन्सिबिलिटी। न्यासं कृतवान्, निक्षेपं कृतवान् इति अर्थः। निवेदितवान्, नी विद् इति कश्चन धातुः अस्ति। तत्र तत्र अहं गणानां नामानि अपि लिखितवान्। किमर्थम् इत्युक्ते तद् अस्माकं परिचयः भवतु इति। वादिः इति गणस्य नाम, तुदादिः इति कस्यचन गणस्य नाम, अदादिः इति अन्यस्य कस्यचन गणस्य नाम इति अस्माकं तत्र श्रवणसंस्कारः भवतु इति अहं लिखितवान्। नी इति उपसर्गः, विद् इति धातुः, पुनश्च अत्र तवतु प्रत्ययः। निवेदनं कृतवान्, निवेदनं कृतवान् नाम विज्ञापनम्, आवेदनं, समर्पणं, विषयस्य समर्पणं कृतवान् इति अर्थः। कुतः, तत्र कुत्र अस्ति? कुतः इति प्रश्नं करोति किल, शापवाक्यं मया न श्रुतं, कुतः? कुतः इत्यस्य कः अर्थः? किमर्थम्? अव्ययम् अस्ति, पदस्य स्वरूपम् अव्ययम् अस्ति, किन्तु अस्य पदस्य कः अर्थः? कस्मात् कारणात् इति अर्थः। केनापि तत्र हैंड रेज कृतं वा? साक्षात् द्रष्टुं न शक्नोमि, अतः न केनापि हैंड रेज कृतं। कस्मात् कारणात्, यदा कारणविषये पृच्छ्यते चेत् तत्र पंचमी विभक्तेः प्रयोगः एव आधिक्येन भवति। पंचमी विभक्तिः तृतीया विभक्तिः, एत्वर्ते तृतीया अथवा पंचमी इति अस्ति। कस्मात् कारणात् इत्यस्य शॉर्ट फॉर्म अस्ति कुतः। संतानः, संतानः इति पदस्य कः अर्थः? वंशः, लीनियेज, अन्वयः अथवा अपत्यं, चिल्ड्रन् इत्यपि अर्थः स्वीकर्तुं शक्यते। तत्र किं? कुशानां शयने सुप्तः। कः कुशानां शयने सुप्तः? एषः नृपः। तर्हि कुशः, कुशम् अहं रूपद्वयमपि लिखितवान्, यतोहि कुशशब्दस्य लिङ्गद्वयम् अस्ति, पुल्लिङ्गरूपम् अपि रूपम् अस्ति, इति अर्थः। किन्तु कुशः इत्यपि दृश्यते, कुशं, कुशं, कुशे, कुशानि, कुशः, कुशौषाः इति रूपद्वयमपि अस्ति। पुनः जागरूकः, अन्तिमं वाक्यम् अस्यां कथायां। जागरूकः धेनुम् 21 दिनानि सेवितवान्। जागरूकः, जागरूकः नाम जागरणशीलः अथवा जागरिता अथवा जागरणकर्ता इत्युक्ते अवेक् इति। किन्तु तत्र वस्तुतः कः अर्थः? अप्रमत्तः, वितौट् गिविंग स्कोप फॉर एरर। He was very careful, with full attention he did the 21 days of seva for the putri of Kamadhenu, Nandini. Nandini sevam 21 dinani raja. He made misrepresentations to Kamadhenu. Now he doesn't want to make another error. Now he is doing prayaschitta karma.
So being very alert, he has done this. Apramattaha savadhanataya stitaha. With that frame of mind, full attention, he has done this seva. So some padam, familiarity to build your Sanskritam vocabulary. In the Paricha Grantha, you anyway have the English or Kannada translation, but I want to improve your Samskrita Pada Sampattihi, the vocabulary of Sanskritam. So I have given some Paryaya Padani. So here atra aham likami abhyasa karyam. Atra abhyasa karyam kathayam visheshya visheshana bhavasya prayogan lakshayitva likata. Wherever you see visheshya visheshana bhava, visheshya visheshana bhava, you tell. Then etesham vakyanam prayoga parivartanam kuruta. If it is in kartari, you write it in karmani. If it is in karmani, you write it in kartari. I have given some 6 sentences. Okay. Dileepaha vasishtam drashtum sankalpitavan sudakshina sahitaha vasishtashramam gatavan vasishtaha karanam achintayat tatra tvam devendram sevitavan shapavakyam maya nashrutam nrupaha angīkritavan. Okay. Any questions so far that you would like to ask on this portion that we have covered? I will not get listed, but I want you to do Pada Samskaraha. When I say Pada Samskaraha, what I intend is you should be able to say Tatra Moola Rupam Kim, Kim Lingam, Ka Vibhaktihi, Kim Vachanam. That is for Nama Shabdaha. If it is for Kriya Padam, then you have to say, if at all there is an Upasarga, then Kaha Upasargaha, Kaha Dhatuhu, Kaha Lakaraha, Kaha Purushaha, Punascha Kim Vachanam. So I have given an example. Kalpa Vrukshasya, Atra Kalpa Vruksha Shabdaha. Pullingam. Shashti Vibhaktihi Ekavachanam. Achara. Atra A iti Upasargaha. Charriti Dhatuhu. Lot Lakaraha. Madhyama Purushaha Ekavachanam. Like that, I will list a few more. I have not yet listed here. I will list a few more words. Like that, you have to do the Pada Samskaraha. When I say Pada Samskara, this is what in do. So I have given 2 examples. Subantasya ekam udaharanam, Tigantasya ekam udaharanam. Subantaha nama tadeva nama padasya iti arthaha. Nama padasya. Tigantasya ityukte kriya padasya. Kriya padasya. Then the last thing is Parichaya Granthe Saptadashe Pute in the 17th page number 17 in the English version. Etesham prashnanam etesham uttaram likata. There are some 5 questions. Surya Vamshaha, Raghu Vamshaha iti kutaha prasiddaha, Dilipasya acharyaha kaha, Nrupaha swarge kam sevitavan, Nandini ka, Dileepaha katidinani Nandinim sevitavan. 5 simple questions. You have to write the answer for those 5 questions. This is your to complete the karyam. You have time till next Saturday. Shvaha pataha nasti. Shvaha asmakam viradinam pataha nasti. Ataha etad abhyasa karyam samapayitum bhavatam sakashe sapta dinani santi. Ataha bhavatam bharaha na bhavati iti aham chintayami. कोऽपि प्रश्नः अस्ति वा अत्र? अस्तु, अग्रे गच्छामः. इदानीम् अग्रे अन्वयक्रमः इति अस्ति. एकनिमिषम्, अहं तत्र चार्जर् स्थापयामि. चार्जर् इत्यस्य कृते किं तमस्ति संस्कृते? शक्तिग्राहकम् इति वा? विद्युत् शक्तिग्राहकम्. अन्वयक्रमः. अन्वयक्रमे एते अंशाः भवन्ति. प्रप्रथमे यदि कश्चन श्लोकः अस्ति चेत् तत्र अस्माभिः
पदविभागः कर्तव्यः। तत्र सन्धियुक्तानि पदानि भवन्ति, तेषां सन्धियुक्तपदानां विभजनं। तदनन्तरम् अन्वयः। अन्वयः नाम वाक्यरूपेण लेखनम्। इदानीं रामः वनं गच्छति, कदाचित् श्लोके गच्छति रामः वनं, गच्छति वनं रामः इति विपरीततया क्रमः दृश्यते। सर्वदा आदौ कर्तृपदं, तदनन्तरं कर्मपदम्, अन्ते क्रियापदम् इति लिख्यते चेत् तदा पठितॄणाम् अवगमनं सुलभं भवति। किन्तु श्लोकेषु तत्र छन्दः अपि अनुसर्तव्यं भवति। छन्दः तद् मनसि कृत्वा कवयः किं कुर्वन्ति, पदानि इतस्ततः स्थापयन्ति। अतः अन्वयः नाम वाक्यरूपेण लेखनं, यत्र आदौ कर्तृपदम्, अनन्तरं कर्मपदम्, अन्ते क्रियापदम्। तदनन्तरं तृतीयं सोपानं भवति प्रतिपदस्य अर्थः। अत्र परीक्षानिमित्तम् आङ्ग्लभाषया वा कन्नडभाषया वा भवन्तः लेखितुं शक्नुवन्ति। अस्माकम् अभ्यासार्थम् आदितः एव संस्कृतेन पर्यायपदस्य लेखनस्य अभ्यासः भवतां सर्वेषां भवतु। तर्हि पर्यायपदस्य लेखनम्। अन्ततो गत्वा किं तात्पर्यम् इत्युक्ते भावार्थः, किम् उद्दिष्टं, what is the intended meaning. So first is separating the words that are joined, second is writing it in the form of a sentence, then identifying the meaning of each word, and then coming to the conclusion of bhavartha, intended meaning. Although this is the order that has been recommended in the Parichaya Grantha, I am of the personal opinion that we have to make a small change. That small change is I would like to shift 3 to position number 2 and number 2 to position number 3. Which means first we'll do Padavibhagaha. After separating the words, then I should know the meaning of the words. Only then I can arrange it in the form of a sentence. Without knowing the meaning, how can I arrange it in the form of a sentence? I'll find it very difficult. So first Padavibhagaha, then Pratipadam Arthaha, then Anvayaha, then Bhavarthaha. This is the order which makes more logic to me. एतद् युक्तम् अस्ति, अयं क्रमः युक्तः अस्ति, अतः अहम् एवं रूपेण कर्तुम् इच्छामि, भवन्तः अपि एवं रूपेण कुर्वन्तु, अनन्तरं शक्यते चेत् परिवर्तनं कुर्वन्तु. Then now in अस्माकं पाठ्यक्रम, what they have done is they have taken shlokas from Moola Ramayanam, Valmiki Ramayanam. Sakshat they have taken from Valmiki Ramayanam. There the very first shloka is in our Patyakrama is this. So there is something called as Sankshepa Ramayanam. Sankshepa Ramayanam nama Sankshepa Ramayanam nama before that I'll pause. Any questions you want to ask? Atra prashnasya avakashah asti. Okay. So Sankshepa Ramayanam comes in the very beginning of Ramayanam. It is there as part of the Balakandam, where the entire Ramayanam story is summarized in 100 shlokas. Sankshepa Ramayanam. There is a famous saying in Sanskritam, Shatashlokaihi Panditaha. Shatashlokaihi Panditaha. If we can fully master 100 shlokas, master means not by hearting, not about just closing eyes and telling, but knowing every word, knowing the Vyakaranam aspect, knowing the Alankara aspect, knowing the Tatparyarthaha, then we have mastered Sanskritam. Actually speaking, between Pravesha to Kovida, you are given an opportunity to do 100 shlokas. So here also, in the first chapter, there is only one shloka. Ikshvaku Vamsha Prabhavo Ramo Nama Janeshhrutaha Niyatatma Mahaviryo Dhyutiman Dhrutiman Vashi. But in subsequent chapters of the Parichaya Grantha, for each chapter there are 2 shlokas. So in that manner, 40 shlokas of Balakandam of Ramayanam you will cover. Sakshat Valmiki Ramayanam. In the second level itself, we are entering Valmiki Ramayanam. I'll now request Aparna Bhagini, if you are in a position to read, to please read the first shloka, page number 19 in the English version.
Sir, excuse me, sir. There are 2 shlokas, sir, in the first. Yes. Okay, there is one Mangala Shlokam. Because this entire Ramayanam is composed by Maharshi Valmiki, it is our duty to first pay obeisance to Maharshi Valmiki. So anyway, I'll recite that. Pujantam Rama Rameti Madhuram Madhuraksharam Aruhya Kavita Shakham Vande Valmiki Kokilam. Sankshepeణ श्लोकस्य विवरणं करोमि, तदनन्तरम् अपर्णा भगिनी तत्र विद्यमानं श्लोकं पठेत्. वन्दे वन्दे इत्युक्ते नमस्कारं करोमि. अहं वन्दे, अहं नमस्कारं करोमि. अहं कं वन्दे, अहं वाल्मीकि कोकिलं वन्दे. अहं वाल्मीकि कोकिलं वन्दे. अत्र कविः किं करोति? वाल्मीकिः कोकिलपक्षिवत् अस्ति इति वदति. यथा कोकिलपक्षी मधुरं गानं करोति, तथैव एषः महर्षिः वाल्मीकिः मधुरं राम राम इति वदति इत्येवं सः तुलनां कृतवान्. अत्र कविः, यः कविः एतं श्लोकं लिखितवान् सः एवं तुलनां कृतवान्. He has done comparison of Maharshihi Valmiki to the bird. So aham vande, aham namaskaromi. Aham kam namaskaromi? Aham Valmiki kokilam namaskaromi. Aham kim kurvantam Valmiki kokilam namaskaromi. Aham koojantam Valmiki kokilam namaskaromi. Kim kurvantam is engaged in some action. What is that action that Valmiki is engaged in? Kokila kujati. Kujati nama ku iti shabdam karoti. Kila pakshi. Kujantam, aham kujantam. Kujantam Valmiki kokilam vande. Kim kujantam Valmiki kokilam vande? Rama, Rama, iti kujantam Valmiki kokilam vande. So kujati Rama, Rama iti eshaha Valmiki kokilah kujati. Katham kujati? Madhuram kujati. Aham kujantam Rama, Rama iti madhuram kujantam Valmiki kokilam vande. Rama Rama, Kidrusham Rama Rama, Madhuraksharam Rama Rama. Rama iti samanyam padam nasti. Tatra madhuryam asti. Pade eva madhuryam asti. Madhuraksharam Rama Rama iti. Anyani sarvani api padani sahitye prayaha na tavanti madhurani yatha Ramapadam asti. Ramapada shravanena eva sarvesham hridayeshu kaschana apurvaha anandaha udbhavati. Ataha madhuraksharam Rama Rama iti madhuram kujantam Valmiki kokilam vande. Kim krutva eshaha Valmiki kokilah kujati ityukte shakham aruhya. Shakha branches. Vrukshasya bhavyah shakhaah bhavanti. Tarhi aruhya. Aruhya nama arohanam krutva. After climbing upon a branch. Just as the kokila climbs upon a branch and then it makes its beautiful melody, enchanting the heart of all the listeners. So also this Valmiki has climbed upon the branch of poetry, Kavita Shakha. And he has composed Ramayanam, which is delighting. The words itself are sweet, and the sweet words have been recited by him in a doubly sweet manner. The sweet words have been sweetly recited by him. The very name Rama is sweet, and he has made the story of Ramayanam even more madhuram. So that Valmiki kokilam aham namaskaromi. It's always better to take permission and then enter a building. So since we are
entering Ramayanam, it is better to take blessings of its author and then make our pravesha, so that the meaning that is intended by the author for all of us to understand, that meaning alone dawns on us. It is that humility. धन्यवादः रूपालक्ष्मी भगिनी. अस्तु, अधुना आम् अपर्णा भगिनी. इक्ष्वाकुवंशप्रभवो रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो युक्तिमान् धृतिमान् वशी. इदानीं तत्र पदविभागं करोतु भगिनी. इक्ष्वाकु वंश प्रभवः रामः नाम जनैः श्रुतः नियतात्मा महावीर्यः द्युतिमान् धृतिमान् वशी. सम्यक् अस्ति. इदानीं पदविभागः कृतः. तत्र अस्माकं परिचयपाठ्यक्रमे सन्धिविषये अपि अंशाः सन्ति. अतः अत्र इक्ष्वाकु तत्र किम् अस्ति? इक्ष्वाकुवंश प्रभवो प्लस रामः. इक्ष्वाकुवंश प्रभवः किम् अस्ति? क्षम्यताम्. इक्ष्वाकुवंश प्रभवः प्लस रामः. इक्ष्वाकुवंश प्रभवो रामः. तत्र विसर्गस्य लोपः भवति. पुनश्च ओकारः. रामो नाम अस्ति. रामः प्लस नाम रामो नाम उभयत्रापि विसर्गलोपसन्धिः. What is Visargalopasandhihi? Kada Visargalopasandhihi iti? It will be learning in this very Parichaya Stare only. So I am just introducing the names to you. Very good. Idanim Pratipadam Artham Pashyamaha. Ikshvaku Vamsha Prabhavaha. So the Vamshasya Nama asti Ikshvakuhu iti. Ikshvaku Kula Sambhutaha Ramaha. So Ikshvakuhu iti Vamshaha. Asmin Ikshvaku Vamshe Utpannaha. जन्म प्राप्तः कः रामः. प्रभवः नाम उत्पत्ति स्थानम. सो इक्ष्वाकु वंश इज ओनली द उत्पत्ति स्थानम, जन्म स्थानम, उत्पन्न स्थानम ऑफ राम. देयरफॉर विशेषणम ऑफ रामः इज इक्ष्वाकु वंश प्रभवः रामः, द वन हु इज बोर्न इन द लीनिएज ऑफ इक्ष्वाकु. इक्ष्वाकु इति कस्यचन महाराजस्य नाम. इक्ष्वाकुः इति. रामः रामाख्यः पुरुषः, अ पर्सन विद द नेम ऑफ राम. नाम नामधेयं. जनैः जनैः नाम तत्र प्रजाभिः, ऑल द पीपल इन दैट पर्टिकुलर राज्यम, किंगडम. श्रुतः नाम फेमस, ख्यातः, प्रसिद्धः. नियतात्मा. What is the meaning of niyatatma? We can see two components there, niyata and atma. Niyatatma. Antahkaranam nama manah. Swadhine asti yasya saha. The one who has his mind under his own control. Niyamanam. Niyamanam means control. Niyatah atma. One who has his self under his own control. Atra self iti padena manaha eva. So Rama is always self-controlled. He has his mind under his control. Mahaviryaha means Mahaparakrami. Dyutiman, Kantiyuktaha, brilliant. There is a charisma on his face. Tejas ide mukadalli. Dhritiman, dhritihi, nama dhairya samyutaha, filled with dhairyam. Vashi, vashi ityukte controlled. Ityukte jitendriyaha, one who has mastered control of, one who has mastered control over his senses. So this is the pratipadam arthaha. Tippani maham preshayishyami. Idanim anvayam pashyamaha. Aparna bhagini bhavati eva patatu atra tippanim drushva. tippana अन्वयः मम टिप्पणी दृश्यते वा? You are able to see my notes here? No, I'm not able to see your notes. I'm sorry. Oh, I'm very sorry. I think it is being shown, no? अत्र दृश्यते वा? Now I can see.
Oh, till now I thought I was sharing. Oh, I'm very sorry, very sorry. So these are the Pratipadam Arthaha that I have written, which I was telling all of you, which I will share. Idanim tatra Anvaya Bhagam Patatu Bhagini. अन्वयः अत्र रामस्य नैकानि विशेषणानि उक्तानि सन्ति। नियतात्मा महावीर्यः, द्युतिमान् धृतिमान् वशी, इक्ष्वाकुवंशप्रभवः, रामः नाम जनैः श्रुतः आसीत्। आसीत् इति पदस्य अद्याहारः क्रियते। अद्याहारः अस्पृष्टार्थस्य शब्दान्तरेण स्पृष्टीकरणम्। अस्मिन् वाक्ये क्रियापदनं नास्ति, अतः उचितेन क्रियापदेन वाक्यस्य स्पष्टतां साधयितुम् अद्याहारः क्रियते। Atra asmin in Loka there is no Kriya Padam Asit. So like we saw Dileepaha Kim dash Nrupaha Prasiddhaha Nrupaha Asit. So there also Asit iti Kriya Padam Nasit. Asmabihi Adyaharaha Kritaha. In this shloka also there is no Padam called Asit in the shloka, but we are adding that to make it a sentence. Actually, the sentence is only this much. Ramaha Asit. This is the simplest form of the sentence. Ramaha Asit. What kind? Katham Bhutaha Ramaha? Kidrushaha Ramaha? All these are Visheshanani. All these are adjectives for Rama. Ramaha Nama. And again this Ramaha was Shrutaha, famous. Kena Shrutaha? Sarvaihi Janaihi Shrutaha. So, Sarvaihi Janaihi Shrutaha. Kaschana Niyatatma Mahaviryaha Dyutiman Dhrutiman Vashi Yasya Manaha Swadhine Asti Mahaparakrami Kantiyuktaha Dhairya Samyutaha Jitendriyaha Ikshvakuvamshe Samutpannaha Tadrushaha Kaschana Mahapurushaha Yasya Nama Rama Tadrushaha Mahapurushaha Vishrutaha Prakyataha Prasiddhaha Kaschana Asit iti saralaha arthaha. Tadeva ahamatra vistarena likitavan bhavantaha anantaram patantu. Tatra keshanchana padanam aham tatra kim moola shabdaha kaha ka vibhaktihi kim vachanam bhavatam abhyasartam aham etani padani likitavan. Atra tatparyam likitam asti tarhi Avanti Bhagini, Bhavati Patati va? Dr. Avanti, Tatparyam. तात्पर्यं स्वाधीनान्तकरणः स्वाधीनान्तकरण महापराक्रमी कान्तियुक्तः धैर्य जितेन्द्रियः इक्ष्वाकुवंशे समुत्पन्नः रामाख्यः पुरुषः सर्वैः जनैः श्रुतः आसीत्। तादृशः अनेकैः सद्गुणैः युक्तः महापुरुषः यस्य नाम रामः इति आसीत्। सः महाजनः सर्वैः जनैः श्रुतः आसीत्। तदेव किंचित् सरलम् अत्र लिखितम् अस्ति। अस्तु, अनेन प्रथमः श्लोकः अस्माभिः समापितः। अस्माकं ग्रन्थे एतदनन्तरम् अनुवादपद्धतिः अस्ति। तदनन्तरम् अयम् अनुवादपद्धतिः भवद्भिः स्वाध्यायः कर्तव्यः, पेज् नम्बर् 20। तदनन्तरं सन्धिः इति अस्ति। सन्धिविषये अपि भवन्तः किञ्चित् स्वयं पठन्तु, तत्र अधिकं कष्टं किमपि नास्ति, किन्तु तत्र किञ्चित् अत्र विभजनं प्रारूपं दर्शयामि। Sandhi is divided into Swara Sandhihi, Vyanjana Sandhihi and Visarga Sandhihi. Swara Sandhihi, very simple. Wherever there is joining or disjoining of two swaras, Swaraha nama
I itah am aha paryantam. Then that is called as swara sandhi. Vyanjana sandhi, kavarga, chavarga, tavarga, tavarga, pavarga, avargiya vyanjanani, yara, lava, shesha, saha. Wherever the vyanjanas are involved, then it is called vyanjana sandhi. Wherever visargaha is involved, it is called visargaha sandhi. Then within swara sandhi, we have savarna dirgha sandhi, guna sandhi, vriddhi sandhi, yan sandhi, yanta vanta desha sandhi, and purva rupa sandhi. We will learn each one with sufficient examples, animation, exercise sheets, so you don't have to worry at all in this regard. So here in this first chapter, just little bit of exposure is given. Prashnaha asti va mahodaya? आम् कन्नड भाषे संस्कृत संधि ವ್ಯಂಜನ ಸಂಧಿ अस्ति ಕನ್ನಡ ಭಾಷೆಯಲ್ಲಿ ಸಂಸ್ಕೃತ ಸಂಧಿನೂ ಇದೆ, ವ್ಯಂಜನ ಸ್ವರ ಸಂಧಿಗಳಿದೆ. ಸ್ವರ ಸಂಧಿ ನೀವು ಹೇಳ್ದಂಗೆ ಆಗಮ ಸಂಧಿ, ಆದೇಶ ಸಂಧಿ, ಸೊ ಲೋಪಸಂಧಿ, ಎಂಡ್ ಸಂಧಿ ಬಂದು ಅದು ವ್ಯಂಜನ ಸಂಧಿಗಳಲ್ಲಿ ಬರುತ್ತೆ. ಸೊ ಕ ಚ ಟ ತ ಪ ಇದರ ಜಾಗದಲ್ಲಿ ದಕಾರಾದೇಶ ಸಂಧಿ, ಆಗಮ ಸಂಧಿ, ಆದೇಶ ಸಂಧಿ, ಎಂಡ್ ಸಂಧಿ ಇವೆಲ್ಲ ಕನ್ನಡ ಭಾಷೆಯಲ್ಲೂ ಇದೆ. ಯಾರ್ಯಾರು ಕನ್ನಡ ಅಲ್ಲಿ ಕಲಿತಿದೀವಿ ನಾವೆಲ್ಲ ಇದನ್ನ ರೆಫರೆನ್ಸ್ ಆಗಿ ತಗೊಬಹುದು. सम्यक् सम्यक् उक्तं महोदय. प्रायः मूलं तु संस्कृतमेव सर्वासां भाषाणां तद्भवतु नाम. अस्तु, तर्हि अनेन अस्माकं प्रथमः पाठः समाप्तः. तत्र ग्रन्थे सङ्ग्राह्यविषयाः इति अस्ति. फेमस् पेर्स्, फेमस् ट्रयोस्, ट्रेडिशन् इति सर्वम् अस्ति. तदनन्तरं तत्र 23 मध्ये परिचयः, प्रथमः पाठः, प्रश्नाः. That you do for your own swadhyaya, because all the answers are given in the Parichaya Grantha only, for which you can compare and check. My expectation is that you do the Abhyasa Karyam which I give. You have 1 week time. Please submit that by next Saturday. Tomorrow we will not be having any class. Next class will be in next Saturday only. Tomorrow Virama Dinam asti. Then in end of this month, I will indicate the date. We will have our Dvitiya Masa Pariksha. The syllabus, the portions for the Dvitiya Masa Pariksha is first chapter of Parichaya Grantha, 5 videos from that Learn Sanskrit through Sanskrit Conversation, which I said 140 list of videos. In that first 5 videos, and the third is I have sent one link of a story. Tatra kim Pitru Seva, Mata Pitroho Seva eva paramaha dharmaha iti I have sent. Why I have sent is so that listening practice happens. Otherwise you are listening to only one Sanskritam voice, mine or maybe some of your friends. But Dr. Narsimaya Bhatt is a very good person in Sanskritam. He is in Bangalore. He is a Sanskrit teacher in Sudarshan Vidya Mandir school. But more than that, he has learnt in Gurukulam. So Sanskrit is very strong. He is an excellent person. He has narrated over 60 plus stories. First story in that I have sent the link. Based on this, we will have our Masa Pariksha. So with that, I will stop the recording and tell Shanti Mantra. In case there are any doubts, you can ask. Otherwise, we can end the class. Sarve bhavantu sukhinah, sarve santu niramayah, sarve bhadrani pashyantu, ma kaschit dukkha bhag bhavet. Om Shanti Shanti Shanti. How do I stop